यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि
सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः यते रुद्रशिवात्मनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ता विचाकसिः
यते रुद्रशिवात्तनुघोरा पापकाशिनी तया नस्तनवासन्त मया गिरि सन्ताभिचाकसिः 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 यते रुद्रशिवात्तनुघोरा पापकाशिनी
तया नस्तवासन्त मया गिरि सन्ताभिचाकसिः यते रुद्रशिवात्तनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ताभिचाकसिः यते रुद्रशिवात्तनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ताभिचाकसिः यते रुद्रशिवात्तनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ताभिचाकसिः यते रुद्रशिवात्तनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ताभिचाकसिः यते रुद्रशिवात्तनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ताभिचाकसिः यते रुद्रशिवात्तनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ताभिचाकसिः यते रुद्रशिवात्तनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ताभिचाकसिः यते रुद्रशिवात्तनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ताभिचाकसिः यते रुद्रशिवात्तनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ताभिचाकसिः यते रुद्रशिवात्तनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ताभिचाकसिः यते रुद्रशिवात्तनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ताभिचाकसिः यते रुद्रशिवात्तनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ताभिचाकसिः यते रुद्रशिवात्तनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ताभिचाकसिः यते रुद्रशिवात्तनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ताभिचाकसिः यते रुद्रशिवात्तनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ताभिचाकसिः यते रुद्रशिवात्तनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ताभिचाकसिः यते रुद्रशिवात्तनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ताभिचाकसिः यते रुद्रशिवात्तनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ताभिचाकसिः यते रुद्रशिवात्तनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ताभिचाकसिः यते रुद्रशिवात्तनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ताभिचाकसिः यते रुद्रशिवात्तनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ताभिचाकसिः यते रुद्रशिवात्तनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ताभिचाकसिः यते रुद्रशिवात्तनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ताभिचाकसिः यते रुद्रशिवात्तनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ताभिचाकसिः यते रुद्रशिवात्तनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ताभिचाकसिः यते रुद्रशिवात्तनुघोरा पापकाशिनी तया नस्तवासन्त मया गिरि सन्ताभिचाकसिः यते रुद्रशिवात्तनुघोरा पापकाशिनी
तया नस्तनवासन्त मया गिरि सन्ताभिचाकसिः।